हरिः ॐ इदं विष्णुर्बीजकरवेत्रे धानि दधे पदं समूढमस्यपाग्गोसुरे स्वाहा विष्णुराराटमसिद्विष्णुः स्नप्त्रेस्तोऽपिष्णुः स्यूरसिद्विष्णुर्ध्रुवोऽसि वैष्णवमसिद्विष्णवे तवा सशङ्गजकरं सकिरीटकुण्डलं सपीतवसरं सरसेरुहेक्षणं सहारवक्षस्थलकौस्तुभश्रियं नमामि विष्णुं शिरसा चतुर्भुजं गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजनार्थे चरणकमलेभ्यो नमः। दिव्यचन्दनं समर्पयामि त्वाङ्गन्धर्वा अघनौ स्वामिन्द्रस्त्वां बृहस्पतिः त्वामोघधे सोमो राजापितवान्नक्ष्मा दमुच्चत दिव्यचन्दनं समर्पयामि चन्दनस्योपरि अक्षदाम् अक्षन्नमेमदन्दैशवप्रिया अधोखत हस्तोखत स्वभानवोऽप्यपरानविष्टजामते जोजान्विन्द्रते हरे चन्दनस्योपरि अक्षदान् समर्पयामि हरिद्रा कुङ्कुमाक्त सकल सौभाग्यमङ्गलद्रव्याणि समर्पयामि अहिर्वभोगैः पर्जेति बाहुञ्जाय हेतिम्बरिबाधमानः हस्तगनोऽप्यजवाप्ययूनान् पितवान् पुमान् पुमाग्गुसं परिपातु विश्वताः ऋतुकालोद्भव पुष्पम् ओखधेः प्रतिमोदधवं मुखपवतेः प्रसूभरेः अश्वा इव सजितवरीर्पेरुधाः पार इष्टवाः ऋतुकालोद्भवानि पुष्पाणि समर्पयामि सायङ्काले नैवेद्यं निवेदयामि।